सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। भारतं नाम गुरुं नमस्कृत्य अलेक्साण्डरः अवदत्, गुरुवर्य, अहं भारतं जेतुं प्रस्थितवान् अस्मि। कृपया आशिषा अनुग्रहीतव्यः अहम् इति। गुरुः अरिस्टाटलः क्षणकालं यावत् तस्य मुखमेव निर्निमेषं दृष्ट्वा अवदत्, भारतं जेतुं सर्वथा न शक्नुयात् भवान्। सर्वदा आशीर्वचनेन एव अनुगृह्णतः गुरोः मुखात् एतादृशं वचनं श्रुत्वा अलेक्साण्डरः नितरां दिग्भ्रान्तः। सः असन्तोषमिश्रितेन स्वरेण अवदत्, किमर्थं न शक्येत? अपरां सैन्यमस्ति मम, धनबलम् अपि न न्यूनम्। अतः तत्रत्यान् सर्वान् राज्ञः विजित्य संहृत्य वा भारतं मच्चासनाधीनं करिष्यामि एव। भवतः सैन्यबलं धनबलं च अपरां स्यात्, किन्तु भारतस्य जयाय तत् बलं सर्वथा अकिञ्चित्करम्। अरिस्टाटलः अवदत्, भारतं जेतव्यं चेत् अन्यविधं कीदृशं बलम् अपेक्षितं? कुतूहलेन अपृच्छत् अलेक्साण्डरः। भवता भूभागाः अधीनीक्रियेरन्, सम्पत्तिः अपि सम्पाद्येत, किन्तु एतादृशेषु भारतत्वं नास्ति। वस्तुतः भारतत्वं भवति तत्रत्यायाम् आध्यात्मिकतायां। सा च आध्यात्मिकता तत्रत्यान् निःस्पृहान् सन्यासिनः अवलम्बते। भवान् सैन्यबलेन तत्रत्यान् राज्ञः जयेत्, राजानः तु शासनव्यवस्थायाः निर्वाहकाः। ते अपि सन्यासिनां पुरतः विधेयाः। अतः राजचक्रस्य जयात् अपि भारतं जीतं न भवेत्। एवं तर्हि अहं सन्यासिनः एव जेष्यामि। तत् श्रुत्वा उच्चैः हसित्वा अवदत् अरिस्टाटलः, भोः राजा, त्वं तान् कथं जेतुं शक्नुयाः? भ्रान्तिः तव। ते यत् इच्छन्ति तदहं दास्यामि तेभ्यः। धनराशिमेव तेषां पुरतः उपस्थापयिष्यामि। यत् याच्येत तत्सर्वं दास्यामि इति प्रतिज्ञां करिष्यामि। भवान् यद्यत् भौतिकं वस्तुं दातुं सज्जः स्यात्, तत्सर्वं तृणाय मन्यन्ते ते। धनादिकं कटाक्षेणापि ते न पश्यन्ति, सर्वथा निःस्पृहाः ते। एवं तर्हि कथं जेतुं शक्यताः ते? तान् जेतुम् इच्छा एव अनुचिता। अजय्याः ते। तेषां हृदयस्य प्रतिः तु प्राप्तुं शक्या। तदर्थं विद्या, विनयः, त्यागः, तपोबलम्, आध्यात्मिकविद्यापाण्डित्यम्, उदात्तं चिन्तनम् इत्यादिकम् आवश्यकम्। किं तानि प्राप्तुम् अर्हेः त्वं? न खलु? तथापि दिग्विजयाय प्रस्थितं त्वाम् आशिषा तु अनुग्रहणीयाम् एव। विजयी भव। भारतस्थान् देशान् जयन् एव भारतीयं वैशिष्ट्यम् अवगन्तुं प्रयासं कुरु इति अवदत् अरिस्टाटलः। तस्य मुखमेव आश्चर्येण पश्यन् अतिष्ठत् अलेक्साण्डरः।